हरि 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 गोविन्द श्री हरि हरि गोविन्द। विद्वज्जनैरुचिरविद्रुमपङ्क्तिरेषा विज्ञायतां मददरादधराखिलेति। प्रत्यक्षतः प्रकटनाय पयोधिकन्ये कर्णे बिभर्षि किमु विद्रुममालिकां त्वम्। कपोलौ ते मातः कनकमयताटङ्कसुषमा जरागाधारक्तौ जनजननि यत्रैव निहिताः। अपि प्रौढेन्द्रद्विट् परिवृढवपुः पाटनकराः समाख्यामन्वर्थां ददति नरसिंहस्य नकराः। कान्तौ भातः कपोलौ तव यदुपगतां कर्णरत्नांशुपूरम् सम्प्राप्तं चुम्बनेषु प्रियतमवदनादम्बताम्बूलरागम् मत्वा हस्ताङ्गुलीभिस्त्वम् असनरुचिभिः मार्जनैर्द्विस्त्रिरुक्तम् तं दृष्ट्वा दर्पणे ह्रीभरणमितमुखी हास्यते प्रातराल्या। पाण्डिम्ना हसतेव कैटभरिपुः पाणिस्तशङ्केन तम् पद्मावासिनि पर्यजीह सदसौ स्यालं हि जैवाकृतम् हित्वेषं प्रभुरित्यमुं प्रति परिहासाय वक्त्रात्मना जातेनैव मतः कृतो हिमरुचा त्वत्कन्तरात्मादरः। अन्तस्तोष्मोद्धाराद् गृहीतम् अखिलाम्बकं सदमनेन पाञ्चशरजन्यमभितः प्रतिगर्जति कन्दरा त्वदीयेयम्। चक्राङ्कतामुपगतं स्तनमुन्नतं ते वीक्ष्यातितिक्षुरयमुच्छ्रयवांस्ततोऽपि कण्ठत्वमेत्य शिरसा निजभुक्तमुक्ता हारं च वाहयति तेन तवाम्ब शङ्कः। जनस्त्रिलोकी जननी स्तनौ ते कथं पयोजे कथयत्यशेषः। चतुर्मुखात् अर्भकजीवनाय जातं तयोरेव पयो हि भूयः। अमृतकलशव्यूहेशात्मोद्भवेषु पयोदिनां त्वयि कुचमिषाध्वौ निक्षिप्तौ विवर्धयितुं जगत्। अमृतसहजे यद्दुक्ता स्वादनोल्बणपाण्डिम द्रुहिणरसनावासाद् गौरी बभूव सरस्वती। न जातु चिद्वर्ण विपर्ययं गतौ गुणोत्तरौ कन्दुककञ्चुकौ तयोः। स्वमित्रमाद्यं कुरुते रमेन्तिमं बिभर्ति मूर्ध्नाद्वधुरोजभूमिभृत्। पुरस्त्वदीयाङ्गपुरप्रवेशे पुराणगोपालभृतावनङ्गः उरोरुहक्षीरघटौ च पश्यन् उच्चैस्तरान्नन्दति सिन्धुकन्ये। पुष्पेषु पूजा विधिमाचरिष्यन् पुण्याह कुम्भाविव पद्मनाभः पयोनिधेः पुत्रि महाक्षतैस्ते पयोदरा अम्ब परिष्करोति। परामिमामुन्नतिमश्नुवाते स्मराम्ब सद्यस्तनभूभृतौ ते चराचराणामधिपोऽपि चक्री करार्पणं देवि ययोः करोति। हन्तस्तनौ तव विभागकथानभिज्ञौ कन्दर्पमातरत एव करादिषु त्वम् अङ्गान्तरेषु पृथगाभरणं दधाना हारं त्वयोरपि तयोरपृथक् ददासि। मुष्णादिमेदिनिभृतां श्रियमुन्नतानां सूर्याश्रितं परिहसत् अपि साधु चक्रम् ऊर्ध्वं च पश्यति रमेद्वधुरोजयुग्मम् ईदृक्चरित्रमविवेकिनि नैव चित्रम्। उच्चैरदन्वाजवतीर्णशक्त्यो भूयांसि पातुं क्षमयोः पयांसि मातर्महाहारसमृद्धिभाजोः युक्तं हि पीनत्वमुरोजयोस्ते। विवेकवार्ता विरहेऽपि पद्मे गुरुत्वभाजोऽस्य कुचद्वयस्य गिर्युत्तमा बिभ्रति शिष्यभावं क्षमादराणां क्षममेतदेषाम्। रमे कराभ्यां रचितार्दनस्य त्रैलोक्यभिक्षोरतनुप्रदानं स्तनावुदारौ तनुतस्तवेमौ तृणीकृताष्टापदशैलशृङ्गौ कुचौ हिरण्याचलसम्पदं ते प्रह्लादहेतु नियतं भजेते तनोति मातस्तत एव नूनं नृकेसरी तत्र न कक्षतानि। उत्तुङ्गयोस्तुल्यमुरोजयोस्ते गदन्ति खर्वं कथमम्ब कुम्भम् तत्कार्यभूतः प्रतयत्यगस्त्यः तत्र स्वहेतौ परिमाणमेतत्। रतव्रतारम्भ कृतेरतीशो हरिद्रया लिप्तमदोक्षजाय माता रमे मङ्गलनालिकेर युगं ददौ किं त्वदुरोजयुग्मम्। तवायमम्बस्तनयोसखायौ ददाति कुम्भौ शिरसेति नूनम् ग्राहग्रहाद्रातुमहो गजेन्द्रम् त्वरा हरे क्वापि पुरा विरासीत्। उरोजयुग्मं तव युक्तिभूम्ना करीन्द्रकुम्भौ कथयन्ति मातः आभाति तस्योपरिमौक्तिकश्री रोमालिशुण्ढा च लसत्युपान्ते। चन्द्रेण चक्रमिथुनं कृत विप्रयोग त्रासादपेक्षित तदीय जनावलम्बम् वक्षोरुहद्वयमिषेण विदुस्वसस्ते प्राप्याङ्गमृच्छति निरन्तर सङ्गतिं तत्। सोढुं कराभिहतिमप्रभवन् वधूनां त्राकः कन्दुक स्तनत्याम्ब तवावतीर्णः तत्राप्यहो भजति शौरिकरोपमर्थम् क्षिप्तः सुदृक् क्वणमर्दनानि। नित्योल्लसद्गुसृणधातु हृद्यौ मातस्तव स्तनगिरि जयतः कठोरौ अध्यापितं कठिनतामरविन्दनाभेः आलिङ्गनेषु किल येन भुजान्तरालम्। घटिकाशतविश्रुतोच्छ्रयम् घनसाहित्यमतस्तनद्वयम् कुरुते कविचक्रनिर्जयम् कमलेकान्तगुरुप्रबोधयम्। सुरतरुचिरलीला शोभितोऽसोऽभितिश्रीः पृथुलकुचयुगम् त्वम् प्रेयसे देवि दत्से स तु तदपि गृहीत्वा चापलादम्बरम् ते हरति परहिरण्यम् हर्तुरेष स्वभावः। उन्नमत्सरम् अनुन्नमत्सरम् कन्दुके कलश सिन्धु कन्यके पीनतोषितमपीनतोषितम् बाधिते युगमुरोरुहोरहो। उदग्रहारम् कुचमण्डलम् ते जनार्दनो देवि जगत्यधीशः निपीडयत्येष करग्रहेण कारुण्यवार्ता क्व हिरण्यहर्तुः। मदम्ब भोग्याय तमाल्यजुष्टे तव स्तनद्वन्द्वगिरीशमौलौ निकाममुद्वृत्तदया निपत्य लुटत् असौहार सुरस्रवन्ती। पीतस्तनस्ते कमले शिशुत्वे पितामहः सोजनि नित्यतृप्तः सदा तदास्वादकरः समुक्ता हारोऽम्बकेनापततापिधानम्। कल्याणि भावत्ककुचाग्रजाग्रत् प्रत्यग्रहार स्फुटमौक्तिकानि प्रायः सुमेरुम् परितश्चरन्ति पटूनुडूनीव परिस्फुरन्ति। स्तनयोरणयोस्तवाम्बुराशे स्तनये दीव्यति दिव्यहारयश्चिः परितः पृथुलारविन्दकोशम् प्रचलन्ती कलहंसमालिकेव। मदनोपवने मदुम्बदेहे तव बाहे कृतवल्लिका विमोहे नवपल्लव पुल्लपुष्पभूयम् यदुपर्यङ्गुलयो नखाश्चयान्ति। अम्बोजबन्धुरयमम्बुरुहाण्डवीयान् तत्सन्निधिम् जिगमिषुस्तनये पयोदेहे अम्बोजमम्ब तव हस्ततयावतीर्णम् सौवर्णकङ्कणमिषान् निकषासमिन्दे। आम्रेडितत्वत्कर पद्मरागः अद्युज्ज्वलै कङ्कण पद्मरागैः लीलाशुकोदाडिमबीजलुप्तो विश्वम्भर प्रेयसि विप्रलब्धः। कृताञ्चनौ काञ्चन कङ्कणस्त सङ्क्रन्तनग्रावमहस्तरङ्गैः कल्याणि पाणि गणतस्तरां ते। शैवालमालाबिरिवारविन्दे। इन्धे तावकपाणिशोणिमभर कल्याणि नैसर्गिकः पद्मे कङ्कण पद्मराग किरण श्रेणीभिरभ्यायितः तत्संरूढबिडाललोचन सुहृद्वैदूर्यवीक्षाभयाद् गज्जद्विभ्रमगीरवारणगणायासेन चाम्रेडितः। काञ्चित् कवीन्द्र कवनादपि कोमलं ते कल्याणि पाणितलमम्बुजनाभकान्ते अश्रान्तमर्तिषु बहुष्वभितन्यमान दानश्रमाद् अरुणिमानमुपैति नूनम्। न केवलं नागनगेशकान्ते हस्तो ननु स्वर्ण गतोऽधिकस्ते यं सम्प्रधानी कुरुते स निःस्वं सोऽपि क्षितौ स्वर्ण गतोऽधिकः स्यात्। असावनष्टा पदमर्तिनं द्राक् अष्टापदावासमहो विदाय आपत्कदा दूरकमब्धिकन्ये करोति कल्याणि करस्त्वदीयः। दीनादानैस्त्वत्कराब्जादुपातैः देवि स्थाने स्वर्णवत्त्वं प्रपन्नाः आसन्ने ते सिन्धुकन्ये दीनाः चित्रं नित्यं भान्ति लक्ष्मीकुमाराः। कनत्कनक कङ्कणोल्बणमणि गृणीश्रेणिका महासरिदुदञ्जितं मकरमत्स्यरेखावृतम् प्रसह्य मधुनाशनं कृतवतैव कृष्णेन ते कराम्बुरुहमिन्दिरे कलितपीडनं राजते। स्वरणस्फुरत् बहुविधोर्मिकमब्धिकन्ये रत्नाकरं तव करं निगदन्ति सन्तः आक्रान्त सर्वभुवनो हि जनार्दनोऽसौ दुर्दर्शतां व्रजति यस्य परिग्रहेण। पालकं सुमनसां तव स्थिर चायमब्धितनये समाश्रये पञ्चशाकमिह भव्यकल्पकं दानवारिपदपोषणक्षमम्। जननि मरकताधि सार्धमारक्तरत्नैः विदुमुखि निहितस्ते व्यर्थमेवोर्मिकासु प्रसृमरकरदीधित् अङ्गुरैरङ्गुलीनाम् परिभजति यदोऽसौ पद्मरागाविशेषम्। रागं रमे तव शुभाङ्गुलिसङ्गलब्धं वीटीमुरान्तकमुखे प्रकटीकरोति मुक्ता सवर्ण नवचूर्णगणागवल्ली पर्णात्मनो न खलु रागकथान्यतास्याः। भवान्धकूपे पतिताय मह्यं दुर्मोच कर्मोत्कर कर्कशाय करावलम्बं कमले ददासि तदञ्जलं ते तत एव रक्तम्। ददति न कास्तवाम्ब तनुहेमलताभभुजा रुचिरकरारविन्द चलदङ्गुलिकोटिजुषः सरय सरस्वती जरसमापदनोपनत ह्रदतनुवीचिकाञ्चल समुज्ज्वलपेन तुलाम्। समाननामा सविदुः समानशे दशेह भावानिति मातरीष्यया प्रशस्तयोस्तावकहस्तयोर्विदुः दशावतारान् विदधेन कात्मना। विभाति वाराशिवरेण्यकन्यां प्रशस्तहस्तो लसितो नकात्मा विदुर्विचित्रागम एव नूनं नासौ तुलामेति यतः पदापि। क्षत्रं तदेव कथयन्ति बुधाक्षतेभ्यो यद्रायते यदुपतेर्दयिते ततोऽहम् यत्प्रत्युदक्षतशतं तनुते प्रियाङ्के नक्षत्रमेव तदवैमि नखं त्वदीयम्। पाथोजाक्षभुजान्तरालवसतेः पद्मालयायाश्चिरम् पाण्योर्दक्षिणवामयोस्थितिमति पद्मे दिशेतां श्रियम् यत्रैकं हरिदृश्ययोर्मुकुलितं केतातदाक्षिण्यवत् योगोत्ताद्रुवमन्यतेति हसितं दाक्षिण्यशाल्याश्रयात्। रोमालिं त्रागुद्गतां नाभिरन्ध्राद् व्यालीं विद्म पद्मगेहे भवत्याः गाढो रोजस्मेरहाराग्रजाग्रत् रत्नं नूत्नं तच्चिरस्यं प्रतीमः। शौरे सूरात्मनोक्ष्णः समजनियमुनेत् उत्कतेष्येव गङ्गा जाताङ्ग्रौ तस्य गौणी किल तदपि तवापत्यतेऽन्यत्र निन्दाम् तस्या कर्तुम् तवासौ किमभवदुदरे भानुजारो मराजी व्याजात् विश्वाम्ब पत्न्या विदुरुदरभवम् मुख्यवृत्त्या ह्यपत्यम् जेतुम् कंसारिमारात् व्यवसितमधिकामाजि सङ्कस्तनक्ष्माम् पृथ्व्यामभ्याशदेशे तव जयति तयोरोमरेकाशतग्नी दत्तेनाभिरमे सज्जगनधरणि बृन्मण्डले यन्मुकोऽध्यत् तप्तायः पिण्डपातस्थलनियमकृते क्लृप्तगर्धप्रतीतिम् अभ्युद्गताधर रस ग्रहणाय रोम रेखा प्ररूढम् उत्तुङ्गसङ्गतमुरोजगिरीन्द्रयुग्मम् उल्लङ्घितुम् चिरमुपायमुदीक्षते किम् रत्नावली तव रमे वरमेकलायाम् अङ्गारपङ्क्तिरविदूरगता तु तस्याः रोमावली तदुपजात विशीर्णमूल धूमाकृतिम् वहति शक्रमणीव नीला निःश्रेणिका नाथ दृशोरुरोज दुर्गादिरोहे तव रोमरेखा लावण्यलक्ष्मी वरवेणिका वा रतीश भूपाल कृपाणिका वा सत्त्वद्गर्भसमुद्भवोऽपि अयुत शुक्सन्धायकैः सायकैः पञ्चेषु पितरम् च वञ्चयति तत् पञ्चायुधम् माधवम् लग्नानूनमतो जगज्जननि ते रोमावलिच्छद्मना तादद्रोहि सुत प्रसुद्युपनता दुष्कीर्तिरेवोदरे रज्जुम् रोमालिरूपाम् गुरुकुचकलशालम्बिनीम् जीवनार्ति प्रातस्त्वन्नाभिवापि परिसरमनयन् मन्मतो जात तृष्णः दृष्ट्वा तामत्यगातामिह न पुनरलम् दैर्घ्यमस्या इति श्रीः तामौजत्तत्र रज्जुम् न तृश उपरतिः शम्बरत्वं न स्यात् ऋग्विग्रमे ननु यौवनात्मा नाभिबिलावटयुतोदरवेदिकायाम् यूपम् मिनोति तव रोमलता स्वरूपम् शङ्केस्य सङ्कतमुरोजयुगम् च शालम् रतीशमातस्तव रोमवल्लिका मयि मनोज्ञा यमुना पुनातु माम् वलित्रयम् यत्र तरङ्गविभ्रमम् बिभर्ति हाराम् शुचयश्च पेनताम् स्तनाद्रिबाजी स्थिरहार शोभा सुधाम्बुधौ रोमलता मुरारेः वटच्छदः स्यादुदरम् तवाम्ब वलित्रयम् चित्रमिहोपधानम् नाभीसरोरोधसि नालिकेर द्रुमभ्रमम् रोमलता दधाति तदग्रलग्नौ तनुतस्तव श्रीः स्तनौ पुनस्तत्फलयुग्मशङ्काम्। हरि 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 गोविन्द श्री हरि हरि गोविन्द।